नमस्कारः भगिनि। नमस्ते भगिनी, आरम्भं कुर्मः वा? आं भगिनि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लभी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। नमः सर्वेभ्यः। नमः सर्वेभ्यः। श्रूयते किल? आं भगिनि। यादवाभ्युदयः इत्यस्मिन् महाकाव्ये प्रथमसर्गे षट्षष्टितमं श्लोकम् अधुना वयं पठिष्यामः। पूर्वस्मिन् श्लोके तेषां दर्शनं ददुः इति अन्ते आसीत्। अस्मिन् श्लोके ततस्तं ददृशुः, ते दृष्टवन्तः इति आरम्भः। तत्र ते भगवन्तं विष्णुं पश्यन्ति, देवाः ब्रह्मादयः। कथं पश्यन्ति? शेषशय्याम् आरूढं भगवन्तं पश्यन्ति। तत्र उत्प्रेक्षां करोति कविवरः। कथम् इव पश्यन्ति? शरत्कालीनमेघस्य उपरि वर्षर्तुमेघाः सन्ति इव दृश्यते इति उत्प्रेक्षा। वयं श्लोके विवरणं द्रक्ष्यामः। ततस्तं ददृशुर्देवाः, ततस्तं ददृशुर्देवाः शेषपर्यङ्कमास्थितम्, शेषपर्यङ्कमास्थितम् अधिरूढशरन्मेघम्, अधिरूढशरन्मेघम् अन्यादृशमिवाम्बुदम्, अन्यादृशमिवाम्बुदम्। ततस्तं ददृशुर्देवाः शेषपर्यङ्कमास्थितम् अधिरूढशरन्मेघम् अन्यादृशमिवाम्बुदम्। पदच्छेदं कुर्मः। ततः तं ददृशुः देवाः शेषपर्यङ्कम् आस्थितम् अधिरूढशरन्मेघम् अन्यादृशम् इव अम्बुदम्। क्रियापदं ददृशुः इति क्रिया। ददृशुः नाम दृष्टवन्तः। लिट् लकारे प्रथमपुरुष बहुवचनं भवति। ते ददृशुः, ब्रह्मादयः ददृशुः। ददर्श इति एकवचने भवति। ददृशुः। के ददृशुः? देवाः ब्रह्मादयः। कं ददृशुः? तं भगवन्तं। कीदृशं तम्? आस्थितम्, उपविष्टं। कुत्र आस्थितम्? शेषपर्यङ्कम् आस्थितम्। कथम् इव ददृशुः? अधिरूढशरन्मेघम्
अन्यादृशम् अम्बुदम् इव। कदा ददृशुः? ततः ततः परं यदा आविरभूत् इति उक्तं, ततः परं सहसा आविरभूत् इति उक्तम् आसीत्। ततः तदनन्तरं झटिति तत्समनन्तरं ददृशुः इति अन्वयः भवति। ततः देवाः शेषपर्यङ्कम् आस्थितम् अधिरूढशरन्मेघम् अन्यादृशमम्बुदम् इव तं ददृशुः। प्रतिपदार्थं पश्यामः। ततः सुरैः अभिष्टुतः भगवान् सहसा दर्शनं ददौ इति पूर्वमुक्तं। ततः परं देवाः ब्रह्मादयः शेषपर्यङ्कम् आस्थितं शेषरूपां शय्याम् अधिरूढं। पर्यङ्कः इत्युक्ते मञ्चः। अधिरूढशरन्मेघं, शरन्मेघस्य उपरि। शरत्कालीनमेघाः श्यामाः न भवन्ति, तादृशाः मेघाः शरन्मेघाः। शरदीभवाः मेघाः शरन्मेघाः। तस्य तेषाम् उपरि, मेघस्य उपरि मेघः इति भवति। एतत् प्रसिद्धं नास्ति इति कारणेन अत्र उपमा अलङ्कारः न। अधिरूढशरन्मेघं, शरन्मेघस्य उपरि अन्यादृशम् अम्बुदम् इव। अन्यादृशम् इत्युक्ते लोकोत्तरं, विलक्षणं, विशिष्टम्। अम्बुदम् इव, मेघम् इव। अम्बुनि ददाति इति अम्बुदः तमिव ददृशुः। ते तं विष्णुम् अपश्यन्, ददृशुः, अपश्यन्। एतस्य श्लोकस्य तात्पर्यं भवति, ते ब्रह्मादयः शेषपर्यङ्कशायिनः विष्णोः दर्शनं प्राप्तवन्तः। शरत्कालीनघनस्य उपरि स्थितं वर्षर्तुमेघम् इव धवलादिशेषम् अधिरूढं नीलाभं विष्णुं ते अपश्यन्। अत्र अतीव सुन्दर उत्प्रेक्षा कल्पिता अस्ति कविवरेण। तस्य वैशिष्ट्यं पश्यामः। कथम् एवं चिन्तितमस्ति इति अत्र विशेषभागे अस्ति। शेषस्य धवलत्वात् शरन्मेघरूपता। किमर्थं शेषस्य कल्पना शरन्मेघः इव कृता इति चेत् शेषस्य धवलत्वं भवति। आदिशेषः धवलः, श्वेतः, अतः शरन्मेघरूपता। मेघोपरि मेघस्थितिः उत्प्रेक्ष्यते अत्र कविवरेण। एकविधमेघस्य उपरि अन्यविधमेघः इति उत्प्रेक्षा, संभावना, कल्पना इति। शरन्मेघेन सह वर्षर्तुमेघस्थितिं संभाव्य एवम् उक्तम्। एवं संभाव्यते किल, एतदेव उत्प्रेक्षा उच्यते। वयम् उत्प्रेक्षायाः अपर उदाहरणानि पूर्वं दृष्टवन्तः। अत्र उत्प्रेक्षायाः उदाहरणं पुनः भवति। पदानां विवरणं पश्यामः। शेषपर्यङ्कं, शेषः एव पर्यङ्कः, शेषपर्यङ्कः तं कर्मधारयः भवति। आस्थितम्, आङ् उपसर्गपूर्वक स्थाधातोः तप्रत्ययान्तं रूपम्। अकारान्तः पुल्लिङ्गः आस्थितशब्दः, अस्थितशब्दः द्वितीया विभक्तिः एकवचनम्। आस्थितं तं दृष्टवन्तः देवाः इति। अधिरूढशरन्मेघं, शरदः मेघः शरन्मेघः, अधिरूढः शरन्मेघः येन सह
अधिरूढ़ शरन्मेघः तम्। आरूढ़ः इति अर्थः। अन्यादृशम्, अन्यस्य सदृशः, अन्यादृशः तम्। अम्बुदम्, अम्बूनि ददाति इति अम्बुदः तम्। ददृशुः, दृश् धातुः लिट् लकारः प्रथमपुरुषः बहुवचनं। ददर्श, ददर्श, ददृशु तुः ददृशुः इति। शरन्मेघस्य उपरि वर्षर्तुमेघस्य अप्रसिद्धस्थितिः भवति। एवं एतत् लोकप्रसिद्धं न भवति किल। उपमायां यथा उपमानं भवति तथा नास्ति। एतत् सम्भाव्यते इति कारणेन सम्भावनारूप उत्प्रेक्षालङ्कारः अत्र इति। श्लोकं सकृत् पठामः। ततस्तं ददृशुर्देवाः शेषपर्यङ्कमास्थितम् अधिरूढशरन्मेघम् अन्यादृशमिवाम्बुदम्। सप्तषष्टितमं श्लोकं पश्यामः। सः पुनः तस्य दर्शनस्य विवरणम् अग्रे उच्यते। महालक्ष्म्या सह, महालक्ष्म्या सहितः सः दर्शनं ददुः इति। ते दर्शनं प्राप्तवन्तः इति। पत्न्या सह निषेदुष्या, पत्न्या सह निषेदुष्या पद्मलक्षणलक्ष्यया पद्मलक्षणलक्ष्यया स्वेच्छयैव शरीरिण्या स्वेच्छयैव शरीरिण्या सूचितैश्वर्यसम्पदम् सूचितैश्वर्यसम्पदम्। पत्न्या सह निषेदुष्या पद्मलक्षणलक्ष्यया स्वेच्छयैव शरीरिण्या सूचितैश्वर्यसम्पदम्। पत्न्या सह निषेदुष्या पद्मलक्षणलक्ष्यया स्वेच्छया एव शरीरिण्या सूचितैश्वर्यसम्पदम्। अत्र क्रियापदमेव नास्ति खलु इति आरम्भे भाति स्म सकृत् दर्शनेन, किन्तु सूचितैश्वर्यसम्पदम् इति द्वितीयापदमस्ति। पूर्वतनश्लोकात् तं ददृशुः इति वयम् अध्याहारं कुर्मः। तं ददृशुः तर्हि कीदृशं तं? सूचितैश्वर्यसम्पदं तं। कया सूचितैश्वर्यसम्पदं? पत्न्या। कीदृश्या पत्न्या? सह निषेदुष्या, स्वेन सह स्थितया। केन सह? स्वेन सह इति पृथकपि अन्वेतुं शक्नुमः, नो चेत् सह निषेदुष्या इति अपि एकत्र अन्वेतुं शक्नुमः। पुनः कीदृश्या पत्न्या? पद्मलक्षणलक्ष्यया। पुनः विशेषणमस्ति शरीरिण्या। कथं भूतया शरीरिण्या? स्वेच्छया एव। तर्हि अन्वयः भवति स्वेन सह निषेदुष्या। स्वेन इति पदम् अत्र अध्याह्रियते। पद्मलक्षणलक्ष्यया स्वेच्छया एव शरीरिण्या पत्न्या सूचितैश्वर्यसम्पदं तं ददृशुः, देवाः ददृशुः इति। प्रतिपदार्थं पश्यामः।
सः निषेदुष्या स्वेन साकं निषण्णया निषण्णा उपविष्टा निषेदुषी इत्युक्ते उपविष्टा इति अर्थः पद्मलक्षणलक्ष्यया पद्मम् एव चिह्नं लक्षणम् इत्युक्ते चिह्नं तेन दृश्यया तेन चिह्निता भवति एक कैरेक्टरिस्टिक् भवति किल महालक्ष्म्याः देव्याः सा पद्मगन्धा पद्मिनी पद्ममाला अलङ्कृता इति तस्य बहु विशेषणानि भवन्ति पद्मासना इति एवं तस्याः करे पद्मम् अस्ति तर्हि पद्मलक्षणलक्ष्यया पद्मचिह्नेन चिह्निता पद्महस्तया तादृश्या स्वेच्छया एव शरीरिण्या कर्मवश्यतां विना स्वेच्छामात्रेण कर्मवशत्वं नास्ति शरीरधारणे देव्याः लक्ष्म्याः कर्मवश्यतां विना अस्माकं मनुष्याणां तु कर्मवशात् वयं शरीरं प्राप्नुमः किन्तु भगवतः देव्याः च तथा न भवति स्वेच्छया एव करुणया ते शरीरं धारयन्ति न तु कर्मवशात् कृपावशात् शरीरधारणं कुरुतः न तु कर्मवशात् इति अत्र बोद्धव्यम् शरीरिण्या शरीरधारिण्या सर्वत्र तृतीया तया सह इति कारणेन सर्वत्र तृतीया अस्ति पत्न्या श्री महालक्ष्म्या सूचित ऐश्वर्य संपदं तया सूचितः ऐश्वर्य वैभवः इति अर्थः तत्र अतः एव तृतीया पत्न्या सूचितं किं सूचितं का सूचिता ऐश्वर्य संपत् सूचिता अस्ति सूचित ऐश्वर्य संपदम् ऐश्वर्य संपत् इत्युक्ते सुजन सार्वभौम राजभावः इति तत्र व्याख्याने उच्यते इत्युक्ते जगत्पतित्वं सूच्यते भगवतः चक्रवर्ती अस्ति जगतः भगवान् तद् केन सूच्यते लक्ष्मीः महालक्ष्म्या सह सः भगवान् विराजते इति हेतोः तस्य परत्वं सूच्यते जगत्पतित्वं सूच्यते तत् जगत्पतित्वं प्रख्यापयति महालक्ष्मी देवी तया सह भगवान् तया सह आसीनः तया सह विराजमानः जगत्पतिः इति प्रख्याप्यते तादृशः सूचित ऐश्वर्य संपत् तं भगवन्तं परमपुरुषं ते ददृशुः ते देवाः अपश्यन् तत्र तात्पर्यं पश्यामः शेषशय्याम् अधिरूढया पद्महस्तया स्वेच्छया शरीरधारिण्या स्वभर्तुः परत्वख्यापिकया वल्लभया सहितं महाविष्णुं ते देवाः अपश्यन् पश्यतु अत्र सर्वत्र भगवतः ये गुणाः सन्ति तादृशाः गुणाः देव्याः महालक्ष्म्याः अपि अत्र प्रोक्ताः शेषशय्याम् अधिरूढौ द्वौ उभौ अपि भगवान् शङ्खचक्राभ्यां चिह्नितः भवति चेत् महालक्ष्मी पद्म लक्षणेन लक्षिता भवति स्वेच्छया शरीरधारणं करोति भगवान् तथैव देवी अपि अनन्तरं स्वभर्तुः परत्वं ख्यापयति श्रिया सह आसीनः इति कारणेन भगवान्
परत्वं पर भगवतः परत्वम् अत्र उच्यते। एवम् एतादृशीं देवीं ते दृष्टवन्तः। एतादृश्या देव्या सह भगवन्तं ते दृष्टवन्तः। अत्र विशेष अंशाः के इत्युक्ते मानवं शरीरं कर्माधीनं भवति। श्रीमहालक्ष्म्याः तु कर्म अभावे अपि स्वेच्छाकृतं, स्वेच्छया स्वीकृतम्। पुरुषसूक्ते ह्रीश्चते लक्ष्मीश्च पत्न्यौ इति उक्तप्रकारेण लक्ष्मीपतित्वमेव विष्णोः परत्वभावद्योतकम् इति उच्यते। अतः एव अत्र एतत् पदप्रयुक्तमस्ति कविना सूचितैश्वर्यसम्पदम्। पत्न्या सूचितैश्वर्यसम्पदं भगवन्तं ते ददृशुः इति। पदविवरणं द्रक्ष्यामः। निषेदुष्या इति पदमस्ति। आरम्भे सदिल् विशरण गत्यादि इति धात्वर्थः भवति। नि इति उपसर्गः अस्ति। तत्र क्वसु इति प्रत्ययः भवति। भाषायां सदवसश्रुवः इति सूत्रमस्ति। एतेभ्यः धातुभ्यः परस्य लिटः इत्युक्ते लिट् स्थाने वसुप्रत्ययः भवति आदेशरूपेण, विकल्पेन भवति। अतः एव निषेदुषी इति रूपम् अत्र। वयम् अन्यत्र तु लिट् लकाररूपं दृष्टवन्तः स्याम। आससाद, उपससाद इति तत्तु लिट् रूपं भवति। अत्र निषेध, उपेयिवान् इत्यादिकं दृष्टवन्तः किल, तादृशं किञ्चन रूपम्। कालिदासमहाकविः अपि रघुवंशमहाकाव्ये द्वितीयसर्गे दिलीपः कथं धेनोः सेवां करोति इत्यत्र वदति। स्थितस्थिताम् उच्चलितः प्रयातां निषेदुषीम् आसनबन्धधीरः इति। धेनुः यदा स्थिता तदा सः अपि स्थितः, यदा सा प्रयाता तदा सोऽपि गतः, यदा सा उपविष्टा निषेदुषीं तदा सः अपि आसने आसनबन्धं बन्धे धीरः तत्र अविचलितः आसीत्, क्षमया उपविष्टः इति अर्थः। पद्मलक्षणलक्ष्यया, पद्ममेव लक्षणं, पद्मलक्षणं लक्षणं चिह्नं, पद्मलक्षणेन लक्ष्या, पद्मलक्षणलक्ष्या तया। अत्र तृतीया अस्ति तया। स्वेच्छया, स्वस्य इच्छा, स्वेच्छा तया। शरीरिण्या, शरीरम् अस्याः अस्ति इति शरीरिणी तया। तद्धितान्तं पदं सूचितैश्वर्यसम्पदं, सूचिता ऐश्वर्यसम्पत् यस्य सः। अत्र भगवतः विषये सूचितैश्वर्यसम्पत् भगवान्, सूचितैश्वर्यसम्पदं भगवन्तं। सूचिता ऐश्वर्यसम्पत् यस्य सः सूचितैश्वर्यसम्पत् तम्। एकवारं पठामः। पत्न्या सह निषेदुष्या पद्मलक्षणलक्ष्यया स्वेच्छयैव शरीरिण्या सूचितैश्वर्यसम्पदम्। अत्र अस्मिन् श्लोके यथा उत्प्रेक्षा अस्ति तथैव इतरश्लोकेषु
सन्ति तद्दर्शितमस्ति अस्माकं टिप्पण्यां तद् वयं सावकाशम् अवलोकयामः यदा समयः भवति तदा। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेंकटेशाय वेदान्तगुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः भगिनी।